നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी प्रमुख तमिळ् चलच्चित्रनायिकां श्रीमती तृषां महोदयां विरुद्ध्य कृते परामर्शे तमिळ्नाडु रक्षपुरुषसङ्घः विपक्ष नेतारं श्री उदयगिरि स्टालिन् महोदयम् आकस्कारिकत्वेन न्यग्रहीत्। मद्रास् उच्चन्यायालये श्री उदयगिरि स्टालिन् महोदयेन समर्पिते प्रतिभाव्य विषये 12 होरा समयात् पूर्वमेव अस्य निग्रहणं समभवत्। तमिळ् वेट्रि कळगम् अथवा TVK वनिता संघस्य आवेदने एव अस्य निग्रहणं। कावेरी नदीजल प्रश्नं सम्बन्ध्य अनेन कृते भाषणे तृषाम् अधिकृत्य अनेन परामर्शितं म्लेच्छभाषणमेव व्यवहाराय निमित्तम् अजायत। तञ्जावूर् देशादेव ईदृशभाषणं समभवत्। मुख्यमन्त्रिणं श्री जोसेफ् विजय महोदयं तृषां च सम्बन्ध्य अनेन कृतं भाषणं सामूहिकमाध्यमद्वारा अद्यावधि बृहती चर्चा सम्पत्स्यते। अत्यन्ते घोरे प्रचण्डादपे फ्रान्स् राष्ट्रे मृतानां संख्या 6,000 उपरि स्वास्थ्याधिकृताः रेखाङ्किताः सन्ति। जून् मासस्य 17 दिनादारभ्य जुलै मासस्य अन्तिमवारं यावत् 20 दिनेषु च मृतानां संख्याः 74,621 अभवन्। सर्वकारः स्वास्थ्यसङ्घश्च अनवरतं यत्नं कृतवन्तः अपि मृत्संख्या वर्धन आशङ्करीत्या एव कल्पयति। धन्यवादः।